शानावार्यानाम् शयन्तीश्चर्षणीनाम् भोजाचाविभेषजम् दुर्मित्रानः पौषधयः सन्तु दुर्मित्रास्तस्मै भूया दुर्योऽस्मान् द्वेष्टियम् च वयम् द्विष्मः ओहेष्टामयो भवता न भोज्य दधातन हेरणाय चक्षसे शिवतमोरसप्तस्य भाजयते हनः क्षतिरिव मातरः स्वामरङ्गमामभोजस्य क्षयाय जिन्वता भोजनयता च नः पृथिवे शान्ता साग्निना शान्ता सा मे शान्ता सुजगम् शमयतु अन्तरिक्षकम् शान्तम् तद्वायुना शान्तम् तन्मे शान्तकम् शुचकम् शमयतु शान्ता सा नित्येन शान्ता सा मे शान्ता सुजगम् शमयतु पृथिवी शान्तिरन्तरिक्षकम् शान्तिर्द्यौ शान्तिर्दिश शान्तिरवान्तर दिशा शान्तिरग्निःशान्तिर्वायुः शान्तिरादित्यः शान्तिश्चन्द्रमा शान्तिर्नक्षत्राणि शान्तिरापः शान्तिरोषधयः शान्तिर्वनस्पतयः शान्तिर्गौ शान्तिरजा शान्तिरश्वशान्ति पुरुषशान्तिर्ब्रह्म शान्तिर्ब्राह्मणः शान्तिः शान्तिरेव शान्तिः शान्तिर्मे अस्तु शान्तिः गम् शान्त्या सर्वशान्त्या मह्यम् द्विपदे चतुष्पदे च शान्ति करोमि शान्तिर्मे अस्तु शान्तिः श्रीश्च ह्रीश्च धृतिश्च तपो भेदा प्रतिष्ठा श्रद्धा सत्यम् धर्मश्चैतानि तिष्ठन्तु मामाविश्रीश्च ह्रीश्च धृतिश्च तपो भेदा प्रतिष्ठा श्रद्धा सत्यम् धर्मश्चैतानि उदायुषा स्वायुषा दोषधीनागम् रथेनात्तर्जन्यस्य सुष्मे प्रदत्तामृतागम् तनो चक्षुर्देवहितम् पुरस्तात् शुक्रमुच्चरते अस्येम शरदः सदम् जीवेम शरदः सदम् नन्दाम शरदः सदम् गोराम शरदः सदम् पवाम शरदः सदगुम् शृणवाम शरदः सदम् रभ्रभाम शरदः उदगान् महतोर्णवात् विभ्राजमानः शरीरस्य मध्यात् समावृषभो लोहिताक्षः सूर्यो विपश्चिन्मनसा पुनातु ब्रह्मणश्चोदन्यसे ब्रह्मण आरे ब्रह्मण आवपरमसि धारिते पृथिवे ब्रह्मणा महीधारितमेन महदन्तरिक्ष निबन्धाधार पृथिवेगम् सवे यदहम् ते तदहम् धारयाणि वेदोऽधिव्यस्रसत् वेदामनीषे माविशत